तथा कुमारसंभवे एकादश सर्गः अभ्यर्थ्यमाना विबुधैः समग्रैः प्रौहै सुरेन्द्र प्रमुखैरुपेत्य तं पाययामास सुधातिपूर्णं सुरापगास्वं स्तनमाशु मूर्ता पिबंस तस्याः स्तनयो सुधौघं क्षणं क्षणं साधु समेधमानः प्रापाकृतिं कामपि षड्भिरेत्य निषेव्यमानः खलु कृत्तिकाभिः भागीरथी पावक कृत्तिकाना मानन्दबाष्पाकुललोचनानां तं नन्दनं दिव्यमुपात्तुमासीत् परस्परं प्रौढतरो विवादः अत्रान्तरे पर्वतराजपुत्र्या समं शिवः स्वैरभिहारहेतोः नभो विमानेन विगाहमानो मनोतिवेगेन जगाम तत्र निसर्गवात्सल्यवशाद् विवृद्ध चेतः प्रमोदौ गलदश्रुनेत्रौ अपश्यतां तं गिरिजा गिरीशौ षडाननं षड्दिनजातमात्रम् अथाह देवी शशिखण्डमौलिं कोऽयं शिशुर्दिव्य वपुः पुरस्तात् कस्याथवा धन्यतमस्य पुंसो मातास्य का भाग्यवतीषु धुर्या स्वर्गापगा सा वनलोयमेताः षट्कृत्तिकाः किं कलहायमानाः पुत्रो ममायं न तवायमित्थं मिथ्येति वैलक्ष्यमुदाहरन्ति एतेषु कस्येदमपत्यमीशा किल त्रिलोकी तिलकायमानम् अन्यस्य कस्याप्यथ देव दैत्य गन्धर्वसिद्धोरगराक्षसेषु श्रुत्वेति वाक्यं हृदयप्रियायाः कौतूहलिन्या विमलस्मितश्रीः सान्द्रप्रमोदोदयसौख्यहेतु भूतं वचो वोचत चन्द्रचूडः जगत्त्रयी नन्दन एष वीरः प्रवीरमातुस्तव नन्दनोऽस्ति कल्याणि कल्याणकरः सुराणां त्वत्तो परस्याः कथमेष सर्गः देवि त्वमेवास्य निदानमास्ये सर्गे जगन्मङ्गलगानहेतोः सत्यं त्वमेवेति विचारयस्व रत्नाकरे युज्यत एव रत्नम् अतः शृणुष्वावहितेन वृत्तं बीजं यदग्नौ निहितं मया तत् सङ्क्रान्तमन्तस्त्रिदशापगायां ततो वगाहे सति कृत्तिकासु गर्भत्वमाप्तं तदमोघमेतत्ताभिः शरस्तम्बमधि न्यधायि बभूव तत्रायमभूतपूर्वो महोत्सवो शेषचराचरस्य अशेषविश्वप्रियदर्शनेन धुर्या त्वमेतेन सुपुत्रिणीनाम् अलं विलम्ब्याचलराजपुत्री स्वपुत्रमुत्सङ्गतले निधेहि
अथेतिवादिन्यमृतांशुमौलौ शैलेन्द्रपुत्रीरभसेन सद्यः सान्द्रप्रमोदेन सुपीनगात्री धात्री समस्तस्य चराचरस्य किरीटबद्धाञ्जलिभिर्नभस्थैर्नमस्कृता सत्वरनाकिलोकैः विमानतो वातरदात्मजं तं ग्रहीतुमुत्कण्ठितमानसा भूत् स्वर्गापगापावककृत्तिकादीन् कृताञ्जलिना नमतोऽपि भूयः हित्वोत्सुकान्तं सुतमाससाद पुत्रोत्सवे माद्यतिकानहर्षात् प्रमोदबाष्पाकुललोचनासा नतं ददर्श क्षणमग्रदोभि परिस्पृशन्ति करकुड्मलेन सुखान्तरं प्राप किमप्यपूर्वम् सुविस्मयानन्दबिकस्वरायाः शिशुर्गलद्बाष्पतरङ्गितायाः विवृद्धवात्सल्यरसोत्तराय देव्या दृशो गोचरतां च गम समीक्षमाणा क्षणमीक्षणानां सहस्रमाप्तुं विनिमेषमैच्छत् सानन्दनालोकनमङ्गलेषु क्षणं क्षणं तृप्यति कस्य चेतः विनम्रदेवासुरपृष्ठगाभ्या मादायतं पाणिसरोरुहाभ्यां नवोदयं पार्वणचन्द्रचारुं गौरीस्वमुत्सङ्गतलं निनाय स्वमङ्गमारोप्य सुधानिधान निवात्मनो नन्दनमिन्दुवक्त्रा तमेकमेषां जगदेकवीरं बभूव पूज्याधुरिपुत्रिणीनाम् निसर्गवात्सल्यरसौघसिक्ता सान्द्रप्रमोदामृतपूरपूर्णा तमेकपुत्रं जगदेकमाता युत्सङ्गिनं प्रश्रविणी बभूव अशेषलोकत्रयमातुरस्याः षाण्मातुरस्तन्यं सुधामधासीत् सुरश्रवन्त्याः किल कृत्तिकाभिर्मुहुर्मुहुः सस्पृह मीक्ष्यमाणः सुखाश्रुपूर्णेन मृगाङ्गमौलेः कलत्रमेकेन मुखाम्बुजेन तस्यैकनालोद्गतपञ्चपद्म लक्ष्मीं क्रमात् षड्वदनीं चुचुम्ब हैमे फलं हेमगिरेर्लतेव बिकस्वरं नाकनदीव पद्मम् पूर्वे दिशि नूतनमिन्दुमाभात् तं पार्वतीनन्दनमादधाना प्रीतात्मना सा प्रयतेन दत्त हस्तावलम्बा शशिशेखरेण कुमारमुत्सङ्गतले दधाना विमानमभ्रं लिहमारुरोह महेश्वरोऽपि प्रमदप्ररूढ रोमोद्गमो भूधरनन्दनायाः अङ्कादुपादत्ततदङ्कतः सा तस्यास्तु सोऽप्यात्मजवत्सलत्वात् दधानया नेत्रसुधैकसत्रं पुत्रं पवित्रं सुतया तयाद्रेः संश्लिष्यमाणः शशिखण्डधारी विमानवेगेन गृहाञ्जगाम
अधिष्ठितः स्फाटिक शैलशृङ्गे तुङ्गे निजं धामनिकाम रम्यं महोत्सवाय प्रमथ प्रमुख्यान् पृथून् गणान् शम्भुरथादिदेशो पृथुप्रमोदः प्रगुणो गणानां गणः समग्रो वृषभाहनस्य गिरीन्द्रपुत्र्यास्तनयस्य जन्मन्यथोत्सवम् सम्भवृते विधातुम् सुरन्मरीचिच्छुरिताम्बराणि सन्तानशाखि प्रसवाञ्चितानि उच्चिक्षुपुः काञ्चनतोरणानि गणाभराणि स्फटिकालयेषु दिक्षु प्रसर्पस्तदधीश्वराणा मथामराणामिव मध्यलोके महोत्सवं शंसितुमाहतोऽन्यैर्दध्वानधीरः पटः पटीयान् महोत्सवे तत्र समागतानां गन्धर्वविद्याधरसुन्दरीणां सम्भावितानां गिरिराजपुत्र्या गृहे भवन्मङ्गलगीतकानि सुमङ्गलोपायनपात्रहस्ता स्तं मातरो मातृपदभ्युपेताः निधाय दूर्वाक्षतकानि मूर्ध्नि निन्युः स्वमङ्गं गिरिजातनूजम् ध्वनत्सु तुरीयेषु सुमन्द्रमङ्ग्या लिङ्गोर्ध्वकेशप्सरसोरसेन सुसन्धिबन्धं नन्द्रितुः सुवृत्त गीतानुगं भावरसानुविद्धम् वाता बभुः सौख्यकराः प्रसेदु राशाभिधूमो हुतभुग्धिदीपे जलान्यभूवोन्विमलानि तत्रोत्सवेऽन्तरिक्षं प्रससाद सद्यः गम्भीरशङ्खध्वनिमिश्रमुच्चैर्गृहोद्भवादुन्धुवयः प्रणेदुः दिवौकसां व्योम्नि विमानसङ्घा विमुच्य पुष्पप्रचयान् प्रसस्रुः इत्थं महेशाद्रिसुतासुतस्य जन्मोत्सवे सम्मदयाञ्चकार चराचरं विश्वमशेषमेतत् परं च कम्पे किल तारकश्रीः ततः कुमारः समुदां निधानैः सबाललीलाचरितैर्विचित्रैः गिरीशगौर्योर्हृदयं जहार मुदेन हृद्या किमु बालकेलिः महेश्वरः शैलसुता च हर्षात् सतर्षमेकेन मुखेन गाढम् अजातदन्तानि मुखानि सूनोर्मनोहराणि क्रमतश्चुचुम्ब क्वचित् स्खलद्भिः क्वचिदस्खलद्भिः क्वचित् प्रकम्पैः क्वचिदप्रकम्पैः बालस्य लीलाचलनप्रयोगैस्तयोर्मुदं वर्धयति स्म पित्रोः अहेतुः सच्छुरिताननेन्दुर्गृहाङ्गण क्रीडनधूलिधूम्रः मुहुर्वदन् किञ्चिदलक्षितार्थं मुदन्तयोरङ्कगतस्ततानो गृह्णन् विषाणे हरवाहनस्य स्पृशन्नुमाकेशरिणं सलीलं
सभृङ्गिणा सूक्ष्मतरं शिखाग्रं कर्षन् बभूव प्रमदाय पित्रोः। एको नवद्वौ दश पञ्च सप्त त्यजीगणन्नात्ममुखं प्रसार्य महेशकण्ठोरगदन्तपङ्क्तिं तदङ्कगः शैशवमौघ्यमैषी कपर्दिकण्ठान्तकपालदाम्नोऽङ्गुलिं प्रवेश्याननकोटरेषु दन्तानुपात्तुं रभसी बभूव मुक्ताफलभ्रान्तिकरः कुमारः। शम्भो शिरोऽन्तः सरितस्तरङ्गान् विगाह्य गाढं शिशिरान् रसेन सजातजाड्यं निजपाणिपद्ममतापयद् भालबिलोचनाग्नौ। किञ्चित्कलं भङ्गुरगन्धरस्य न मज्जटाजूटधरस्य शम्भोः प्रलम्बमानं किल कौतुकेन चिरं चुचुम्बे मुकुटेन्दुखण्डम्। इत्थं शिशोः शैशवकेलिवृत्तैर्मनोभिरामैर्गिरिजागिरीशौ मनोविनोदैकरसप्रसक्तौ दिवानिशं नाविदतां कदाचित्। यदि बहुविधं बालक्रीडाविचित्रविचेष्टित ललितललितं सान्द्रानन्दं मनोहरमाचरन् अलभत परां बुद्धिं षष्ठे दिने नवयौवन सकिल सकलं शास्त्रं शस्त्रं विवेद विभुर्यथा। श्री कुमार संभवे महाकाव्ये कुमारोत्पत्तिर्नाम एकादश सर्गः।